अथ श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मानवाः पाण्डवश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानेकं योधन् दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत्। पश्येतां पाण्डुपुत्राः आचार्यमहतीं च द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महेश्वासा भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः। धृष्टकेतुश्च निदानः काशिराजश्च वीर्यवान् कुन्तिभोजश्च शैव्यश्च नरपुङ्गवः। युधामन्युश्च विक्रान्ता कृतभोजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः। अस्माकन्तविशिष्टाये तान्निबोधद्विजोत्तमा नायका मम सैन्यस्य संज्ञातान्तं प्रवीमिते। भवान् भीष्मस्य नन्दस्य कृपस्य समितिञ्जयः अश्वत्थामा विकर्णश्च सौभद्रस्तथैव च। अन्ये च शूरा वदन्ति त्यक्तजीविताः नानाशस्त्रप्रहलाः सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् पर्याप्तं तदमेषेषां बलं भीमाभिरक्षितम्। अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जनयन् हर्षं कुलवृत्तः पितामहः सिंहनादव्यहत्योचै शङ्खं दद्मौ प्रतापवान्। ततः शङ्खाश्च भैर्यश्च बलवानकगोमुखाः सहसैव्याभ्यहन्यन्त सहस्रष्टुमुलो भवान्। ततः श्वेतैर्हयैर्युक्ते महदिस्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदत्मतुः। पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौत्रं दत्त्वौ महाशङ्खं भीमकर्मावृकोदरः। अनन्तविनयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ। काशश्च परमेशासः सन्तीयमहारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चा पराजितः। द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहु सन्धानमुग्रप्रदा। सहोजो धातराष्ट्राणां हृदयानि व्यलालयन् नमश्च पृथिवी चैव तुमुलो विन्नादयन्। अनव्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पादे ननुरुद्यम्य पाण्डवः। ऋषिकेशं तदा वाक्य इदमाहमहीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयाम्यर्जुना यावदेतान् निरीक्षेऽहं योद्धुकामानवस्थितान्। नैर्मया सह योद्धव्य तस्मिन् रणसमुद्यमे योत्स्यमानान् वीक्षेऽहं य एतेऽत्र समागताः। राष्ट्रस्य दुर्बुद्धे युगे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशो गुणाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम्। भीष्मद्रोणप्रमुखतः सर्वेषां च मणिर्जिना उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति। तत्रावश्यस्थितान् पार्थः पितृतेन कपितामहः आचार्यामाकुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीन् तथा। श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान्। कृपया परयाविष्टो ऋषिदन्दितमब्रवीत् अर्जुन उवाच दृष्ट्वेमं वदनं कृष्ण युयुत्सुं समुपस्थितम् सीदन्ते महगात्राणि गृहं च परिशुष्यते। ते मनुष्यशरीरे मे रोमहर्षश्च जायते गाण्डीवं संसदे हस्तात् त्वच्चैव परिजयते। न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि न पश्यामि विपरीतानि केशव। न श्रेयो न पश्यामि हत्वा सजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं
सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगसुखानि च तैमेव स्थिता युद्धे प्राणान् त्यक्त्वा धनानि च आचार्या पितरा पौत्रास्तथैव च पितामहाः मातुला शुशुरा पौत्रा श्याला सम्बन्धिनस्तथा एतानां तु गच्छामि कृतोऽपि मधुसूदना अपित्रैलोक्यराजस्य हेतः किन्नं हीकृते यद्यदान्तराष्ट्रान्नः कापि स्यात् जनार्दन पापमेव श्रयेदस्मान् हत्वैतानातरायिणः तस्मान्नारायं हन्तुं दासराष्ट्रान् स्वबान्धवान् स्वजनं विगतं हत्वा सुखिनस्याम माधव यद्यप्येतेन पश्यन्ति लोकोपातचेतसः कुलक्षयमिदं मित्रद्रोहे च पातकम् कथं न वे अस्माभिः पापादस्मान् निवर्तितुं कुलक्षयमिदं दोषं प्रपश्यन्तिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मः सनातनाः नष्टे कुलं कृत्स्नामधर्माभिभवत्युता अधर्माभिभवान् कृष्णा प्रदुष्यन्ति कुलस्त्रियः प्रेक्षु दुष्टासु वार्ष्णेया जायते वर्णसङ्करः कर्मणर्कायैव कुलज्ञानान् कुलस्य च वदन्ति पितरो दीर्घां लुप्तपिण्डोदकक्रियाः शरीरे कुलज्ञानां वर्णशङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उद्दण्डकुलधर्माणां मनुष्याणां जनार्दना नरवीर्यतं वासो भवति यतशिष्टमा तस्मात् पापं कर्तुं व्यवसिता मया यत्राच्यसुखलोभेन हन्तुं स्वजनमुद्यताः मामप्रतीकारां शस्त्रं शस्त्रपाणयः धातराष्ट्रारणे हन्युः सकमेन्ते मतनं